प्रमाणानि समाप्तानि सन्ति खलु। पंचसु चित्तवृत्तिषु प्रथमा चित्तवृत्तिः प्रमाणम् इति, प्रमाणाकारकचित्तवृत्तिः प्रमाणमपि त्रिविधम् इति प्रदर्शितवान्। इदानीं द्वितीया चित्तवृत्तिः विपर्ययः। प्रमाणचित्तवृत्त्या विरुद्धभूता इयं चित्तवृत्तिः, प्रमाणं विपर्ययः। विपर्ययः इत्यस्य अर्थं सूत्रकारः दर्शयति। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् इति सूत्रम्। यत् मिथ्याज्ञानम् इत्युच्यते। मिथ्याज्ञानं किं लक्षणम् इति चेत् अतद्रूपप्रतिष्ठम्। तत् अतद्रूपप्रतिष्ठालक्षणम्, अतद्रूपप्रतिष्ठलक्षणं यत् मिथ्याज्ञानं तस्य विपर्ययः इति नाम। विपर्यय शब्दस्य सामान्यतः अर्थः वैपरीत्यं, विपरीतता। तत् भ्रान्तिज्ञानम् इति यदुच्यते तदेव अत्र विपर्यय शब्देन उच्यते। प्रमाणं तत् सत्यामेव ज्ञानं साधयति, अत्र भ्रान्त्यात्मकं ज्ञानं विवक्षितं भवति। तस्मात् प्रमाणतः विरुद्धभूता चित्तवृत्तिः विपर्ययः इति अर्थः। भ्रान्त्यात्मकचित्तवृत्तिः विपर्ययः। पश्यामः किं वदति। सः कस्मात् न प्रमाणं, सः नाम विपर्ययः। विपर्ययः प्रमाणम् इति किमर्थं न उच्यते इति चेत् यतः प्रमाणेन बाध्यते। कारणं तदस्ति, प्रमाणेन बाध्यते इत्येव अत्र कारणम्। अर्थात् यत् मिथ्याज्ञानं, भ्रान्तिज्ञानं, भ्रमात्मकं ज्ञानम् इत्युच्यते तत् प्रमाणेन बाध्यते। एवं तु लोके दृश्यते, प्रमाणेन तद् बाध्यते। दूरात् स्थाणुं दृष्ट्वा पुरुषः एव अत्र अस्ति इति भ्रान्तः कश्चित् समीपं गत्वा सम्यक् दर्शनं यदा लभते तदा मन्यते एवं स्थाणुः एषः पुरुषः नास्ति, स्थाणुरेव इति। तर्हि भ्रान्तिज्ञानं प्रमाणेन बाध्यते। तस्मात् प्रमाणे अस्य न अंतर्भावः। प्रमाणरूप चित्तवृत्तौ एव अस्य ग्रहणं न शक्यते इति अभिप्रयन् एवम् उक्तवान्। यतः प्रमाणेन बाध्यते। प्रमाणस्य सामर्थ्यं किं? प्रमाणं नाम तत् भूतार्थ विषयकं भवति। भूतार्थः नाम यथार्थः, सदर्थः, सद्भूतार्थः, भूतार्थः। भूतं नाम स्थितं, यथार्थः इत्यर्थः। भूतार्थ विषयकत्वात् प्रमाणस्य, प्रमाणम् इति यदस्ति तत् वास्तविकार्थ विषयकमस्ति इति कारणात् विपर्ययः प्रमाणेन बाध्यते इत्यर्थः। सांख्यशास्त्रदृष्ट्या योगशास्त्रदृष्ट्या च जगत् मिथ्या इति तु नास्ति। जगन्मिथ्या नास्ति। सत्यात्मके जगति भ्रान्तिज्ञानमप्यस्ति। सत्यम् इदं जगत्, किन्तु अत्र भ्रान्तिज्ञानमपि अस्मान् चालयति, प्रवर्तयति। किन्तु एकमत्र दर्शनक्षेत्रे एकं किञ्चित् आश्चर्यकरमस्ति। ये सत्यं सत्यं सत्यमिति ब्रुवाणाः सन्ति, जगत् सत्यं, तदपि सत्यं, ब्रह्म सत्यं, जगत् सत्यम् इत्यादिकं ब्रुवाणाः ये सन्ति, तेषां मते सत्यं नाम किमिति अद्यावधि न उक्तं। सत्यं नाम किं तत्?
इति न उक्तमस्ति। जगन्मिथ्या इति अद्वैते बौद्धमते च भवति, अन्यत्र जगन्मिथ्या इति तु नास्ति। जगत् सत्यं। सत्यं नाम सत्यस्य लक्षणं किमिति न उक्तम्। अद्वैतमते तु सत्यस्य लक्षणमस्ति, एतत् सत्यमिति। एतत् सत्यमिति कारणात् अन्यत् मिथ्या इति साध्यते अस्माभिः इति तैरुच्यते। किन्तु सांख्यादि अन्यान्यदर्शनेषु सत्यं नाम किम् इति नास्ति। नैयायिकाः अपि अत्र मूकाः। कुत्रचिदस्ति वा सत्यस्य लक्षणम् एतत्? एवं नास्ति। कैश्चिदपि न उक्तमेतत्। सत्यं नाम किं? दृश्यमानत्वं वा विद्यमानत्वं वा किं पृच्छामः? दृश्यमानत्वम् इति तु ते न ब्रूयुः प्रायः। मरीचिकापि दृश्यते। विद्यमानत्वं चेतत् किं? कीदृशं तत्? किञ्चित् कालं यावत् विद्यमानत्वं वा? किं तत्? अतः मध्वाचार्यादयः अपि श्रीकृष्णस्य कञ्चित् श्लोकं वाक्यम् अन्यथयितुं प्रयत्नं कृत्वा हास्यास्पदं जाताः। नासतो विद्यते भावः नाभावो विद्यते सतः इति अस्ति श्लोकः। असतः भावो न विद्यते, असतः भावः न विद्यते। न सत्यम्। असतः असत्पदार्थस्य अस्तित्वं नास्ति। नाभावो विद्यते सतः, सत्पदार्थस्य अभावः न विद्यते, अनस्तित्वं नास्ति। तर्हि असत् सर्वदा एव असत्, सत् सर्वदा एव सत्। तयोर्मध्ये पुनः एक्स्चेंजिंग न भवति। तत्र किमुक्तं मध्वाचार्यैः? तत्र माध्वमते मध्वाचार्य साक्षात् न उक्तं, ते स्पष्टमिति कृत्वा पलायितः। जयतीर्थाचार्य तस्य व्याख्याने किञ्चित् दर्श्यते। पश्यन्तु, तत्र असतः अभावः न विद्यते इति पदच्छेदः। नासतो विद्यते भावः, असतः अभावः न विद्यते। पदच्छेद इत्थं सम्भवति। नाभावो विद्यते सतः। एतत् किमर्थं ब्रवीति तथा सः? असत् सत् इत्यनयोः पार्थक्यं प्रतिपादयितुम् इच्छन् भगवान् प्रकरणे सत्यत्वं प्रतिपादयति वा? प्रकरणम् आलोचयन्तु। शरीरं नश्वरम्, इन्द्रियं मनः प्राणः इत्यादि आत्मभिन्नं यद्यदस्ति सर्वमेव नश्वरम् इति प्रतिपादयन् अस्ति भगवान्। केवलम् आत्मा अविनाशी, न हन्यते हन्यमाने शरीरे इति प्रकरणे प्रतिपादयन् एवम् उक्तवान्। असत् यदस्ति तत् असत्येव, यत् सत् तत् सदेव। तर्हि सत् नाम किं? तत् यत् यद्रूपेण निश्चितं तद्रूपं न व्यभिचरति तत् सत्यम्। यस्य रूपं यथा निश्चितमस्ति तस्य रूपस्य परिवर्तनं किञ्चित् कदाचिदपि किञ्चिदपि कस्मिंश्चित् काले देशे कदापि न सम्भवति तत् सत्यम्। परिवर्तनं किञ्चिद्वा दृश्यते चेत्, दीर्घकालेन वा अस्तु, परिवर्तनं किञ्चिद्वा दृश्यते चेत् तन्न सत्यम्। यत् परिवर्तते तत् कदाचित् नश्यति।
अपरिवर्तनशीलं सत्यम् इति अद्वैतिनाम् अभिप्रायः, यत् नैव परिवर्तते। सत्यस्य लक्षणम् एतत् न भवति इति प्रतिपादयद्भिः भवद्भिः सत्यलक्षणं किमुक्तम् इति ते प्रष्टव्याः। तदा भगवद्वाक्य विरोधः जायते। यत्किंचित् दृश्यमानत्वं विद्यमानत्वं सत्यमिति वक्तुं न शक्यते। अत एव स्याद्वादः इति कश्चित् वादः अस्ति जैनानां, सः सम्यक् अस्ति। यतोहि आसनम् अत्र अस्ति वा इति चेत् स्यादस्ति इत्युच्यते। किमर्थं? कश्चित् जनः तत् स्वीकृत्य गच्छेत् इतः, तदा अस्ति इति व्यवहारो न भवति। अस्ति इति व्यवहारः कदा कर्तव्यः? यस्य सत्ता कदापि न व्यभिचरति तस्य अस्ति इति व्यवहारो कर्तव्यः इति तेषाम् आशयः। यस्य सत्ता व्यभिचरति, परिवर्तिता भवति, सा अस्ति इति वक्तुं योग्यं न भवति। तरङ्गवत्, समुद्र तरङ्गवत्, तरङ्गः अस्ति किम्? अस्ति अस्ति, पश्यतु पश्यतु इति कथनसमकाले एव समुद्रसात् भवति। इदानीम् अस्ति किं? नास्ति। अतः कृष्णेन तत् बहु स्पष्टमुक्तं। किमुक्तं? मध्य श्लोकः अस्ति खलु, अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्त निधनान्येव। पश्यतु, व्यक्तमध्यानि, किन्तु तावता तत् शाश्वतम् इति न मन्तव्यम् इति दर्शयन् अस्ति। तस्मात् जगत् सत्यं सत्यमिति ब्रुवाणानां मनसि किम् अस्ति इति वयं न जानीमः। दीर्घकालिकसत्ता एव सत्यम् इति व्यवहारो वा किं तत्? अस्माकं मते तु सामान्यतया अद्वैतिनां मते अव्यभिचरितसत्तायाः सत्यम् इति नामधेयम्। व्यभिचरितसत्ता न सत्यम्। सत्यमिति शब्देन तस्य न व्यवहारः। विनश्यत् स्वविनश्यन्तं, भगवद्गीताग्रन्थे विनश्यत् स्वविनश्यन्तं बहु स्पष्टं कथयति। रामानुजाचार्यादीनां पक्षेपि तथैव। जगत् सत्यमिति ब्रुवाणाः ते सर्वे सत्यं नाम किमिति न स्पष्टयन्ति। आलोचयन्तु, रामानुजाचार्याणां मते जगत् सर्वं नारायणस्य अवयवः, अङ्गम्। जगत् सत्यम् इति ब्रुवाणैः अत्र उत्पीठिका, अयं ग्रन्थः, एतत् आसनम् इति व्यवहारः कुतः क्रियते? नारायणस्य अङ्गम् इति व्यवहारः अस्तु, कुतो नास्ति? जगत् सत्यमिति भवद्भिः यदि उच्यते तर्हि नारायणस्य अङ्गमित्येव व्यवहारः अत्राप्यस्तु। नारायणस्य अङ्गत्वं भवद्भिः द्रष्टुं न शक्यम्। उत्पीठिका, आसनं, मार्गः, वृक्षः, शिला इति व्यवहारः भवद्भिः क्रियते चेत् नारायण अङ्गत्वं भवद्भिः न साक्षात्कृतं। यच्च सम्प्रति दृश्यमानमस्ति वृक्षत्वं, मार्गत्वं, शिलात्वम् इत्यादि, तत् भ्रान्त्यात्मकमिति बहु स्पष्टं। बहु स्पष्टं खलु? यद्वा इदानीं गृह्यमाणमस्ति तत् नारायणावयवत्वेन न गृह्यते इति कारणात् यच्च गृह्यमाणं तन्मिथ्या, भ्रान्त्यात्मकम् इति स्वयं स्वीकृतं भवति। अतः कथनं बहु सुन्दरं, जगत् सत्यं, किमर्थं न सत्यं, पुरस्तादस्ति खलु इति भाषणं सुन्दरं, तत् क्षोधक्षमं तत्त्वं न भवति।
योगादिषु स एव आक्षेपः जायते। अतः सूत्रग्रन्थे योगप्रत्युक्ताधिकरणमित्येव अस्ति। योगस्य खण्डनभागः ब्रह्मसूत्रे अस्ति, किन्तु भाष्यकारैः तत्र किञ्चित् पैचवर्क् कृतम्। साम्प्रदायिकैः योगदर्शनम् आदृतमस्ति। तस्मात् कारणात् यावता अंशेन अस्मत् श्रुतेः विरोधः जायते, सः अंशः योगशास्त्रीयो वास्तु साङ्ख्यशास्त्रीयो वास्तु यः कश्चित् भवतु सः त्यज्यते अस्माभिः। यावता अंशेन श्रुतेः विरोधो न भवति सः अंशः अस्माभिः अवश्यं गृह्यते। तस्मात् योगस्यापि पुरस्कारः अस्माभिः क्रियते अंशतः इति भाष्यकारैरुक्तम्। पश्यामः, तत्र प्रमाणेन बाधनम् अप्रमाणस्य दृष्टं सत्यं। प्रमाणेन बाधनम् अप्रमाणस्य अवश्यमेव दृष्टं भवति। जगतः अपि बाधा दृश्यते। आत्मस्वरूपावस्थायां जगद्बाधा दृश्यते। स्वप्नावस्थातः यदा बहिरागतः तदा स्वप्नस्य बाधः बहु स्पष्टः। एवं जाग्रदवस्थातः अपि बहिः स्वरूपमस्ति मम इति कश्चित् अद्यापि न आलोचयति। शास्त्रेण बोध्यमानोपि न प्रवर्तते। जाग्रदवस्थातः अपि बहिः स्वरूपे यदा स्थितो भवति तदा जाग्रदवस्थायापि बाधं पश्यति। तस्मात् प्रमाणेन अप्रमाणं बाध्यते, अप्रमाणस्य बाधनं दृश्यते। लोके इत्थमेव अस्ति। सः लौकिकमुदाहरणमत्र उपस्थापयति। तद्यथा द्विचन्द्रदर्शनं सद्विषयेण एकचन्द्रदर्शनेन बाध्यते इति। सत्यं, द्विचन्द्रदर्शनं भवति। तैमिरिकादिदोषे सति अनेकद्रव्यदर्शनं भवति। चक्षुषः कश्चित् दोषः, तस्मिन् दोषे सति किं भवति, पुरस्तात् स्थितः एकः एव पदार्थः द्विधा दृश्यते। यथा अङ्गुल्या चक्षुषा स्पर्शः एवं किञ्चित् क्रियते चेत् पदार्थद्वयं दृष्टं भवति। तद्वत् कश्चन अयं दोषः। द्विचन्द्रदर्शनम् एकचन्द्रदर्शनेन बाध्यते। एकचन्द्रदर्शनं तत् किं? तत् सद्भूतम्। विषयेण एकचन्द्रदर्शनेन द्विचन्द्रदर्शनं बाध्यते। लौकिकं दृष्टान्तमत्र दर्शयेत्, सम्यगेव अस्ति। यथा सर्पज्ञानं रज्जुज्ञानेन बाध्यते, तथैव अत्रापि उक्तम्। सा इयं पञ्चपर्वा भवत्यविद्या। एषा अविद्याया अस्ति, सा पञ्चपर्वा अस्ति। अर्थात् पञ्चप्रकारवती इत्यर्थः। पञ्चप्रकारक अविद्या इत्यर्थः। पञ्चपर्वा अविद्या। सा इयम् अविद्या इति कथयति। भ्रान्तिः इति या अस्ति तस्याः नाम अविद्या। पश्यन्तु, बहु स्पष्टमस्ति अत्र। सा इयम् अविद्या, सेयं पञ्चपर्वा अविद्या। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः, अभिनिवेशाः। अविद्या, अस्मिता, राग, द्वेषाभिनिवेशाः क्लेशाः इति। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। अत्र अविद्या शब्दः द्विधा प्रयुक्तः। प्रथमम् अविद्या इति प्रयुक्तः शब्दः। अविद्यायाः पञ्च प्रकाराः। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। भवति वा एतत्? न भवति। अविद्याप्यन्तर्भाविता मध्ये। तर्हि अविद्याशब्दस्य अभिप्रायभेदः द्रष्टव्यः।
सा इयम् अविद्या अविद्या नाम विपर्ययः भ्रान्तिः इत्यर्थः। तर्हि भ्रान्तेः पुनः पञ्च प्रकाराः, तदा अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। द्वितीयतः उच्चरितस्य अविद्याशब्दस्य भिन्नः अर्थः ज्ञातव्यः। अविद्या, अस्मिता, रागः, द्वेषः, तेषां निरूपणं द्वितीयपादे करिष्यति। तत्रापि सूत्रे तु तथा महत् पार्थक्यं न दृश्यते, महत् पार्थक्यं तथा नास्ति। सूत्रे अस्ति अनित्य अशुचि दुःखात्मकेषु नित्य शुचि किमपि अस्ति दर्शनम्। अविद्यायाः तत्र लक्षणमेकमस्ति। तस्मिन् लक्षणे योगशास्त्रे किमुच्यमानमस्ति इति बहु स्पष्टं दृश्यते। अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुख आत्मख्यातिरविद्या। सत्यम। अनित्य अशुचि दुःख अनात्मसु, अनित्य वस्तुनि, अशुचि वस्तुनि, दुःख वस्तुनि, अनात्म वस्तुनि च क्रमशः पुनः यथाक्रममन्वयः द्रष्टव्यः। नित्य शुचि सुख आत्म ख्याति, आत्मबोध, आत्मदर्शनम, आत्मग्रहणम, आत्मज्ञानम। तर्हि अनित्यम यदस्ति तत्र नित्यम इति ख्याति बुद्धि। अशुचि यदस्ति तत् शुचि शुद्धम इति बुद्धि। यत् दुःखमस्ति तत् सुखम इति बुद्धि। यत् अनात्म वस्तु अस्ति अर्थात् आत्मभिन्नमस्ति तत्र आत्मा इति बुद्धि। अस्य अविद्या इति नाम। तर्हि किं जातम्? अतस्मिन् तद्बुद्धिः एव अत्र तिष्ठति पर्यन्ते। पश्यन्तु, अविद्याम् इत्थमेव अङ्गीकुर्वन्ति। अतस्मिन् तद्बुद्धिः अध्यासः इत्यवोचाम। अविद्यायाः लक्षणं तत्र उक्तमस्ति। अविद्या, अस्मिता, रागः, द्वेषः, अभिनिवेशः। अभिनिवेशः नाम मम मरणं न स्यात्, जननं न स्यात्, दुःखं न स्यात् इति आग्रहः। अस्माकं तत्र एव निश्चयः। मरणं तु न स्यात् कदापि, दुःखं तु न स्यात्। तस्य लक्षणं भवद्भिः अग्रे पठितुं शक्यमस्ति। अस्मिता नाम दृग्दृश्ययोः एकत्वम् अस्मिता इति तत्र सूत्रे उच्यते। तद् दृक् आत्मा पुरुषः, दृश्यं पुरुषभिन्नं सर्वं जगत् अथवा बुद्धितः महत्तत्वादारभ्य सर्वमेव दृश्यं। तयोः एकात्मता इव भवति तस्य अस्मिता इति नाम। सूत्रमेव तथा अस्ति। एकात्मता इव अस्मिता। अतएव अहं स्थूलः, कृशः इत्यादि बुद्धिरस्माकम् अस्ति। एकात्मत्वम् इव, एकात्मत्वमेव नास्ति, एकात्मत्वम् इव भवति। तस्य नाम अस्मिता। रागः, द्वेषः। अनुकूले वस्तुनि इच्छा रागः, प्रतिकूले वस्तुनि अनिच्छा तिरस्कारो द्वेषः।
तस्मात् सुखानुशयी रागः दुःखानुशयी द्वेषः इति सूत्रमेव अस्ति अग्रिमपादे। इति क्लेशाः इति उच्यन्ते। क्लेशाः एते, एतैः क्लेशैः जन्तवः क्लिश्यन्ते, कष्टम् अनुभवन्ति, सांसारिकं कष्टं प्राप्नुवन्ति इत्यर्थः। तर्हि क्लेशानां मूलं भ्रान्तिः, विपर्ययः। तस्य बाधः कथं साध्यते चेत् प्रमाणेन साध्यते। एते एव संज्ञाभिः तमः मोहः महामोहः तामिस्रः अन्धतामिस्रः इति उच्यन्ते इत्यर्थः। एते पञ्च क्लेशाः ये सन्ति तेषामेव क्रमशः नामधेयम् अन्यदन्यदप्यस्ति। तमः अर्थात् अविद्या, अस्मिता मोहः, रागः महामोहः, द्वेषः तामिस्रः, अभिनिवेशः अन्धतामिस्रः। सत्यम्। अविद्या शब्दस्य अद्वैतादि दर्शने प्रथमतः तस्य तत्र किमुच्यते, अविद्या तत्र ज्ञानाभावः भवति। तत् तमः इत्युक्तम्। अत एव तद् अग्रहणम् इति शब्देनापि व्यवह्रियते। अग्रहणम् किमपि न गृह्यते, सुषुप्तौ यथा। अग्रहणं तदेव तमः। अग्रहणम् अस्तीति कारणादेव अन्यथा ग्रहणस्य आस्पदं सम्भवति, अवकाशो जायते। सुग्रहणं यदि जातं, सद्ग्रहणं यदि जातं, अन्यथा ग्रहणं न सम्भवति। सद्ग्रहणमेव स्वरूपावस्थानम्। अग्रहणरूप भित्तिकायाम् अन्यथा ग्रहण रूपं चलच्चित्रं प्रवर्तते। अन्यथा ग्रहणमेव जाग्रत् स्वप्नः इति। एवं मोहः, देहः, अहम् इत्यादि प्रत्ययः मोहः। तन्मयी भावेन मोहः प्रतिष्ठितो भवति। महामोहः तस्य रागः इति नाम। अयं महान् मोहः, मोहोपरि मोहः अयं महामोहः। रागः तत् मम अस्तु, तत् मम अस्तु इति या इच्छा अस्माकं भवति, अयं महान् मोहः। तामिस्रः अयं द्वेषः, तिरस्कारः इत्यर्थः द्वेषः। अन्धतामिस्रः अयम् अभिनिवेशः। तस्यापि लक्षणं सूत्रकारेण अग्रिमपादे वर्णितमस्ति, किन्तु अत्र तस्य विस्तरेण वर्णनं न क्रियते। किमिति चेत् न क्रियते। किमर्थम्? एते चित्तमलप्रसङ्गेन अभिधास्यन्ते। चित्तमल प्रतिपादनस्य प्रसङ्गः कोऽप्यस्ति अग्रिमपादे, तदा अभिधास्यन्ते। इदानीं नास्ति इत्यर्थः। चित्तमलप्रसङ्गेन अभिधास्यन्ते। एतावत् उक्त्वा अत्र विपर्ययः मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम्। तत्र अतद्रूपप्रतिष्ठम् इति शब्दार्थः द्रष्टव्यः। यस्य तस्य रूपं तद्रूपं, न तद्रूपम् अतद्रूपम्। अतद्रूपे प्रतिष्ठा यस्य अस्ति तत् अतद्रूपप्रतिष्ठा। अतद्रूपे प्रतिष्ठा स्थितिः। अतद्रूपे प्रतिष्ठा स्थितिः अस्ति यस्य तत् किं ज्ञानम्। अतद्रूपप्रतिष्ठं मिथ्याज्ञानम्। मिथ्याज्ञानम् इत्यस्य एव शब्दान्तरम् अतद्रूपप्रतिष्ठम् इति लक्षणं तत्तस्य।
मिथ्याज्ञानमित्यस्य लक्षणम् अतद्रूपप्रतिष्ठं। तद्रूपे प्रतिष्ठितं ज्ञानं यत् नास्ति तर्हि अत्र कः भावः अस्ति? रज्जुः इति पदार्थः वस्तुगत्या अस्ति, किन्तु सर्पः इति बुद्धिः जाता अस्ति, तदा तत्र सर्पः इत्याकारकं ज्ञानं तत् असर्पे सर्पः इति बुद्धिः खलु। तर्हि अतद्रूपे तद्रूप प्रतिष्ठा जाता। तर्हि सर्प भिन्ने पदार्थे सर्पः इति बुद्धिश्चेत् अन्यदेव तज्जातं अतद्रूप प्रतिष्ठं ज्ञानं तत्। अतद्रूप प्रतिष्ठं ज्ञानं सर्पं दृष्ट्वा सर्पः इति बुद्धिर्जायते चेत् तद्रूप प्रतिष्ठं ज्ञानं भवति। सर्प भिन्ने सर्पः इति बुद्धिरस्ति चेत् अतद्रूप प्रतिष्ठितं तद् ज्ञानं। तदेव मिथ्याज्ञानम् इत्युच्यते। योगशास्त्रीय पारिभाषिक शब्दः विपर्ययः इति। ईदृशी चित्तवृत्तिरपि अस्मासु सम्भवति, यया चित्तवृत्त्या अस्माकं संसारः प्रवर्तते। ततः परं वदति तृतीय चित्तवृत्तिरस्ति विकल्पः इति। विकल्पस्य किं लक्षणं? शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। शब्दज्ञानानुपाती नाम शब्दज्ञानानुसारी, शब्दज्ञानम् अनुसृत्य यत् प्रवर्तते, यः प्रवर्तते, यः अनुसरति, अग्रे गच्छति, अग्रे प्रसरति। शब्दज्ञानानुपाती वस्तुशून्यः। वस्तुशून्यः नाम यथार्थरहितः, सः विकल्पः इत्युच्यते। विकल्पः इति शब्दस्य अत्र विलक्षणः अर्थः अस्ति। अन्यान्य शास्त्रे यथा वा अथवा इत्यादि अर्थः गृह्यते, सः अर्थः अत्र न। विकल्पः इत्यस्य लक्षणं स्वयमिदानीं भाष्यकारः सम्यक् निर्दिशति। पश्यामः, भाष्ये सम्यक् अर्थः अस्ति। सः, सः नाम विकल्पः, न प्रमाणोपारोही न विपर्ययोपारोही। उपारोही नाम अंतर्भावी इत्यर्थः। प्रमाणांतर्भावी अपि अयं नास्ति, विपर्ययांतर्भावी अपि सः नास्ति। न प्रमाणांतर्भावी अयम्। सत्यं विकल्पस्य लक्षणं तथैव अस्ति। विपर्ययोपारोही च इति उक्तवान्। तर्हि किमेतत्? वस्तुशून्यत्वेऽपि शब्दज्ञानमाहात्म्यनिबन्धनो व्यवहारो दृश्यते। सत्यं लोके इत्थमस्ति। वस्तुशून्यत्वेऽपि शब्दज्ञानमाहात्म्यकारणात् प्रवृत्तः व्यवहारः दृश्यते। निबन्धनं नाम कारणं, निमित्तम् इत्यर्थः। वस्तुशून्यत्वेऽपि वस्तुस्थितिः तथा नास्ति चेदपि इति तात्पर्यार्थः। वस्तुस्थितिः तथा नास्ति, तथापि शब्दज्ञानमाहात्म्य निबन्धनः। शब्दज्ञानमाहात्म्य निबन्धनः। शब्दज्ञानं नाम शाब्दबोधः इत्येव अर्थः। तस्य माहात्म्य निबन्धनः, तस्य तन्माहात्म्य कारणकः। शब्दज्ञानमाहात्म्य कारणात् व्यवहारः लोके दृश्यते। उदाहरणं किम् अस्ति? तद्यथा चैतन्यं पुरुषस्य स्वरूपम् इति। एतन्निरूपणात् पूर्वं युष्माकं परिचितमेकं वाक्यम् उच्यते चेत् तत्र वक्तव्यं किमपि नास्ति। युष्माभिः प्रायः परिचितमेकं वाक्यमस्ति, राहोः शिरः इति। शिरः एव राहुः इति वस्तुस्थितिः। शिरः एव राहुः इति स्थिते राहोः शिरः इति पृथक् किमपि न तिष्ठति। तथापि राहोः शिरः इति व्यवहारः लोके क्रियते। केषुचित् प्रदेशेषु धेनोः गोमूत्रम् इति उच्यते।
धेनोः गोमूत्रं भवति वा? धेनुः एव गौः। एतत् गोमयं कस्य अस्ति? गोः अस्ति वा महिषस्य अस्ति वा इति पृच्छन्ति। एतत् गोमयं धेनोः वा महिष्याः वा इति पृच्छन्ति। तर्हि धेनोः गोमूत्रं न भवति। तद्वत् राहोः शिरः इति न भवति। राहुरेव शिरः, धेनुः एव गौः, धेनोः पुनः गोमूत्रम् इति न वक्तव्यम्। कैश्चित् हाईवे रोड इत्युच्यते, हाईवे रोड अस्ति तत्र, हाईवे रोड। तर्हि हाईवे रोड इत्यनेन किं वे इत्यनेनैव रोड इति अर्थे प्राप्ते पुनः रोड इत्युच्चारः हाईवे रोड। एवमेव राहुः शिरः इति वत् भवति। वस्तुशून्यत्वेपि शब्दमाहात्म्यकारणात् कश्चिदर्थः मनसि स्फुरति। तत् शब्दस्य माहात्म्यं, तत् शब्दप्रयोगे कृते सति कश्चिदर्थः बुद्धो भवति। उदाहरणं दर्शयति चैतन्यं पुरुषस्य स्वरूपम् इति। तदपि राहोः शिरः इति वत् भवति। कथं? यदा चितिरेव पुरुषः तदा किमत्र केन व्यपदिश्यते? सत्यं, चैतन्यम् एव पुरुषः, चैतन्यं पुरुषस्य स्वरूपम् इति न। चैतन्यम् एव पुरुषः, चितिः एव पुरुषः, चितिश्चैतन्यं, चितिरेव पुरुषः। तदा पुरुषस्य स्वरूपं चैतन्यम् इति न वक्तव्यं वस्तुतः। तथा तो शास्त्रे व्यवह्रियते। एवं मोक्षः प्राप्यते, मोक्षस्य स्वरूपं सत् चित् आनन्दः, आत्मस्वरूपं नाम सच्चित् आनन्द इत्युच्यते। आत्मस्वरूपम् इति न, आत्मा एव सत्, आत्मा एव चित्, आत्मा एव आनन्दः। तथा अन्यदुदाहरणं दर्शयति सा परमवलोकयामः। चैतन्यं पुरुषस्य स्वरूपम् इति यदा चितिरेव पुरुषः तदा किमत्र केन व्यपदिश्यते? केन किम् अत्र शब्देन व्यवह्रियते इत्यर्थः। व्यपदेशः नाम शाब्दिकव्यवहारः। किं केन व्यवह्रियते? चितिरेव पुरुषः। भवति च व्यपदेशे वृत्तिः। शब्देन व्यवहारे कृते सति काचित् वृत्तिः मनसि तु सम्पद्यते, उत्पद्यते। उदाहरणं किं? यथा चैत्रस्य गौः। चैत्रस्य, एषा गौः चैत्रस्य इति लोके व्यवहारः क्रियते अस्माभिः। अत्र सम्यक् व्यवहारः एव अस्ति, वैकल्पिकव्यवहारः अयं नास्ति, विकल्पव्यवहारः अत्र नास्ति। चैत्रस्य गौः एषा अस्ति अथवा एषः अस्ति। गौः इति शब्दः पुल्लिङ्गेपि स्त्रीलिङ्गेपि प्रयुज्यते। तर्हि एषः चैत्रस्य गौः इत्यत्र चित्तवृत्तिस्तु जायते वा श्रुत्वा श्रवणादनन्तरं? तद्वत् चैतन्यं पुरुषस्य स्वरूपम्, तत् समाने वाक्ये प्रयुक्ते सति चित्तवृत्तिस्तु जायते। शब्देन व्यवहारे कृते सति चित्तवृत्तिस्तु भवति। चैतन्यं पुरुषस्य स्वरूपम् इति। यदा चितिरेव पुरुषः तदा किमत्र केन व्यपदिश्यते? भवति च व्यपदेशे वृत्तिः यथा चैत्रस्य गौः इति। अन्यदुदाहरणं शास्त्रीयं दर्शयति तथा प्रतिषिद्धवस्तुधर्मा निष्क्रियः पुरुषः। सांख्यशास्त्रस्य सिद्धान्तः एव अत्र अस्ति, अथवा योगशास्त्रस्य वा सिद्धान्तः अत्र अस्ति। पुरुषः कीदृशः? प्रतिषिद्धवस्तुधर्मा। वस्तु नाम पदार्थः, द्रव्यं, प्रकृतिः तत् कार्यञ्च पूर्णतया वस्तु इत्युच्यते।
तर्हि वस्तुनः ये ये धर्माः सन्ति ते धर्माः पुरुषे न सन्ति इति वक्तुम् इच्छति अत्र वक्ता। ता अर्थात् प्रकृतेः ये ये धर्माः सन्ति ते तत्र एकोऽपि धर्मः पुरुषे नास्ति, अयं पूर्णतया भिन्नः इति वक्तुम् इच्छति। तदा एवं शब्दप्रयोगः प्रतिषिद्धवस्तुधर्मा पुरुषः। तर्हि किं जातं? कश्चित् धर्मः पुरुषे अध्यारोपितो जातः। अयं धर्मः कः अस्ति? प्रतिषिद्धवस्तुधर्मत्वं। प्रतिषिद्धवस्तुधर्मत्वरूपः धर्मः पुरुषे आरोपितः। एवं जातं खलु अत्र प्रतिषिद्धवस्तुधर्मा पुरुषः अपि च निष्क्रियः इत्यपि अन्यत् तत्रैव व्याख्यायते। निष्क्रियाः इति शब्दस्य विग्रहः क्रियते कथं? निर्गता क्रिया यस्मात् सः निष्क्रियः इत्युच्यते। क्रियायाः निर्गमनं प्रतिपादयन् अस्ति। निर्गमनं प्रतिपादयन् अस्ति चेत् आगमनं कदा जातम् इत्यपि वक्तव्यं भवति। आगमनं कदापि नैव जातं। नैव जातम् इत्यतः एव निर्गमनस्यापि नास्ति अवकाशः। युष्माकं साहित्यपाठ्यग्रन्थे अशङ्खचक्रो हरिः इत्यत्र हरिः नारायणः इत्यर्थः भवति इति उक्तम्। हरिः इत्यस्य नारायणः इत्यर्थः अन्यार्थः नास्ति इति उक्तम्। कारणं किम् इति चेत् संयोगः सशङ्खचक्रो हरिः संयोगः आसीत्। ततः परम् अशङ्खचक्रो हरिः इति उक्तम्। अशङ्खचक्रो हरिः इति शब्दता अपि पुनः हरिरेव इति उक्तम्। कथम् इति चेत् शङ्खचक्रयोः वियोगः तत्र अस्ति। वियोगः जायते चेत् संयोगः पूर्वं संवृत्तः स्यात्। संयोगस्तु केवलं नारायणे जातः सम्भवितुम् अर्हः। तस्मात् वियोगः अपि नारायणादेव सम्भवितुम् अर्हति, न अन्यस्मात्। यतोहि वियोगः नाम योगसापेक्षः सः। अत्रापि तथैव क्रियायाः निर्गमनं यदि वर्णयति तर्हि पूर्वं क्रियागमनमासीदिति अर्थः तेन स्वीकृतो भवति, किन्तु आत्मनि क्रियागमनं कदापि न जातम्। तर्हि निष्क्रियः पुरुषः इति व्यवहारोऽपि वैकल्पिकव्यवहारः, वस्तुशून्यत्वेपि शब्दमाहात्म्यकारणात् सिद्धः व्यवहारः। शब्दप्रयोगे कृते सति कश्चन अर्थः मनसि स्फुर्तो भवति। शशशृङ्गवत् नास्ति अयम्। पश्यामः, अग्रे भाष्यकारः स्पष्टयति तत्। प्रतिषिद्धवस्तुधर्मा इत्यत्र प्रतिषिद्धवस्तुधर्मत्वम् इत्याकारक कश्चित् धर्मः पुरुषे आरोपितो भवति, यः पुरुषे वस्तुतो नास्ति। तर्हि वस्तुतः का विवक्षा अत्र? मायायाः प्रकृतेः एकोऽपि धर्मः पुरुषे नास्ति इत्येव विवक्षा। धर्मारोपे न विवक्षा, किन्तु शब्दप्रयोगेण धर्मः एव आरोपितो भवति। किञ्चित् लौकिकमुदाहरणं दर्शयति। तिष्ठति बाणः स्थास्यति स्थितः इति। गतिनिवृत्तौ धात्वर्थमात्रं गम्यते। सत्यं। धातुः कः अस्ति? ष्ठा गतिनिवृत्तौ इति धातुः। गतेः निवृत्तिः गत्यभावः। तस्य अर्थः गत्यभावः इत्यर्थः, गतिनिवृत्तिः। तर्हि बाणः तिष्ठति, बाणः स्थास्यति। एतदुदाहरणावगमनात् पूर्वम् अन्यदुदाहरणं वयं पश्यामश्चेत् सम्यक् अवगम्यते। यथा यानं गच्छति।
एवमुच्यते अस्माभिः, यानं गच्छति वेगेन गच्छति इत्यपि व्यवह्रियते। किन्तु वस्तुगत्या आलोच्यमाने यानं न गच्छति जडत्वादेव। गमनक्रिया चेतनधर्मः, प्राणिधर्मः सः, जडधर्मः नास्ति गमनक्रिया। तर्हि तत्र वस्तुतः किं वक्तव्यमासीत्, यानं गमयति तो यानं गम्यते। कश्चित् पुरुषः यानं गमयति इति वक्तव्यमासीत्, किन्तु यानं गच्छति इत्युच्यते। गमयति इति स्थाने गच्छति, तर्हि गच्छति इति वस्तुशून्यः अर्थः। वस्तुशून्यत्वेपि शब्दमाहात्म्यात् अर्थः प्रतीतो भवति। तद्वत् बाणः तिष्ठति न तिष्ठति, यतोहि स्थानमपि क्रिया। स्थास्यति अथवा स्थितः, तत् कालत्रयं दर्शयितुम् एवम् उक्तवान् तावदेव। स्थितः इत्यत्र भूतकालः, स्थास्यति इत्यत्र भविष्यत्कालः, तिष्ठति इत्यत्र वर्तमानकालः। कालत्रयं दर्शयन्नस्ति। तर्हि कालत्रयेपि क्रियामात्रं गम्यते। अत्र बाणकर्तृकक्रिया इति न मन्तव्यं, क्रियामात्रं गम्यते इत्येव वस्तुस्थितिः। अत्र बाणकर्तृकक्रिया इति न, बाणकर्तृकक्रिया अध्यारोपिता भवति, वस्तुगत्या न भवति। यथा यानं गच्छति इत्यत्र यानकर्तृकगमनं न अस्ति तत्र। तर्हि किम् अस्ति तत्र? तत्र यानं कश्चित् गमयति। एवमेव अत्र तिष्ठति बाणः, स्थास्यति स्थितः इति गतिनिवृत्तौ धात्वर्थमात्रं गम्यते। गतिनिवृत्तौ नाम स्थानरूप अर्थे धात्वर्थः यः अस्ति सः गम्यते। धात्वर्थः अवस्थानरूपार्थ एव गम्यते, तत्र बाणकर्तृक अवस्थानं तु न गम्यते इत्यर्थः। तथापि व्यवहारः क्रियते। अन्यदुदाहरणं दर्शयति, तथा अनुत्पत्तिधर्मः पुरुषः न जायते न म्रियते, यद्यद् जायते लोके तन् म्रियते, यद् म्रियते तद् जायते। सत्यं जननं मरणञ्च परस्पर सापेक्षौ अर्थौ। कश्चित् जायते चेत् पूर्वं मृतः, कश्चित् म्रियते चेत् पूर्वं जातो भवति, अन्यथा तद् नैव सम्भवति जगति। सापेक्षौ द्वौ। अतः न जातः इत्यनेनैव न म्रियते, अथवा न म्रियते इत्यनेनैव न जायते। अमरः इति चेत् पुनः अस्य जननमपि नास्ति इत्यर्थः। अमरः नाम देवता अमरः नास्ति अत्र। अमृतो भवति इत्युच्यते खलु। अमृतो भवति चेत् जातोऽपि न भवति। न जायते न म्रियते अयम् अजः। तस्मात् पुरुषः अनुत्पत्तिधर्म। अनुत्पत्तिधर्म उत्पत्तिः एव धर्मः। उत्पत्तिरूपः धर्मः यस्य अस्ति सः उत्पत्तिधर्मः। उत्पत्तिधर्मः यस्य नास्ति, उत्पत्तिरूपः धर्मः यस्मिन् न विद्यते सः अनुत्पत्तिधर्मः। तर्हि अत्र किमुक्तं भवति? अनुत्पत्तिरूपधर्मः पुरुषे अस्ति इति उक्तं भवति। अनुत्पत्तिरूपः धर्मः पुरुषे अस्ति इति खलु अत्र उक्तं शब्दे। शब्दस्य साक्षादर्थः अयम्। अभिप्रायः भिन्नः इति भवतु नाम शब्दस्य साक्षादर्थस्तु अयमस्ति। अनुत्पत्तिरूपधर्मवान् पुरुषः इति स्थितं। तर्हि अनुत्पत्तिरूपधर्मवान् पुरुषः इत्यपि वस्तुतः वक्तुरभिप्रायः न।
अनुत्पत्ति रूप धर्मवान पुरुषः न उत्पत्त्यभाव मात्रम इच्छति सः निषेध मात्रम इच्छति उत्पत्तेः किंतु शब्दबलेन एवं भवति शब्देन तथा उक्तं भवति तर्हि उत्पत्ति धर्मस्य अभावमात्रम् अवगम्यते न पुरुषान्वयी धर्मः अत्र शास्त्रदृष्ट्या आलोच्यमाने किम् अस्ति उत्पत्ति धर्मस्य अभावमात्रम् अवगन्तव्यमस्ति तथैव शास्त्रतः अवगम्यते न पुरुषान्वयी धर्मः पुरुषसम्बद्धतया कश्चित् धर्मः अस्ति इति तु अत्र न अभिप्रायः पुरुषसम्बद्धतया कश्चित् धर्मः अस्ति इति शब्दस्य साक्षात् अर्थस्तु लभ्यते अनुत्पत्तिरूप धर्म पुरुषे अस्ति नैयायिकानां यत् शब्दच्छलं भवति तत्सर्वम् ईदृशमेव तत्वत्व तद्वत्ता वत्तरूप वत्तवत्ता वत्ता इति कृत्वा किं किं साधयन्ति इति वक्तुमेव न शक्यते सर्वं शब्दचमत्कारेण चालयन्ति यथा मया ह्यः उक्तं पर्वतो वह्निमान् धूमात् इति वह्निमानेव इत्यत्र काञ्चित् युक्तिमपि दर्शयन्ति एकं यदा मिथ्या उच्यते ततः परं तत् प्रतिष्ठापयितुं परं मिथ्या वक्तव्या भवति साध्यः कः इति प्रश्ने कृते सति किमुच्यते वह्निमत्वं साध्यमिति न उच्यते वह्निः साध्य इत्युच्यते एवमुच्यते खलु वह्निः साध्या इत्युच्यते अन्यत्र किञ्चित् दोषः जायते चेत् आक्षेपन्ति नैयायिकाः किन्तु स्वस्य प्रसिद्धमनुमानवाक्यं यदस्ति तत्रैव दोषः अस्ति पुरुषान्वयी धर्मः वस्तुतो अत्र न पुरुषान्वयी धर्मस्तु शब्दबलात् अवगम्यते तस्मात् विकल्पितः सः धर्मः तेन च अस्ति व्यवहारः विकल्पितः स धर्मः विकल्पितः नाम किंचित अन्यथयितः किंचित अस्माभिः तस्य मॉडिफिकेशन् कृतं यथार्थतः किंचित एवं कृत्वा स्थापितं तर्हि अत्र भ्रान्तिरस्ति वा न भ्रान्ति यथा कृष्णेन उक्तं यद् गत्वा न निवर्तन्ते तद्धाम परमं मम श्रीकृष्णस्य धाम गच्छन्ति इति कथ्यते गमनं नास्ति इति तेनैव प्रतिपादितं वस्तुतः अचलः अयमात्मा न चलति अयं गमनमस्य नास्ति तत् यद् गत्वा न निवर्तन्ते तर्हि लोकव्यवहारार्थम् इत्थं वस्तुस्थितिं किञ्चित् अन्यथयित्वा व्यवहारं कुर्वन्ति शास्त्रकाराः व्यवहारेऽपि तद्दृश्यते तस्मात् वस्तुगतेः तत्र किञ्चित् अन्यथाभावः अस्ति इति कारणात् अयं प्रमाणेन अन्तर्भवति ईदृश वाक्येन व्यवहारापि साध्यते इति कारणात् एतत् भ्रान्तोऽपि अन्तर्भवति विपर्ययः अपि न अत्र व्यवहारः अस्ति तेन च अस्ति व्यवहारः इति तेन च अस्ति व्यवहारः व्यवहारसाधकः अस्ति अयं शास्त्रार्थः साध्यते इत्थं किन्तु भ्रान्तिज्ञानेन शास्त्रार्थः अपि साधयितुं न शक्यः तर्हि प्रमाणं भवतु न धर्मः अन्यथयितः अस्ति अत्र अन्यथा कृतः तस्मात् विकल्पः इति या चित्तवृत्तिरस्ति सा तृतीया चित्तवृत्तिः इति सूत्रकारस्य अभिप्रायः अस्ति अस्तु पश्यन्तु एवम् आशयं भवन्तः प्रकटयन्ति चेत् वयमप्यङ्गीकुर्मः किन्तु अस्माकं शास्त्रग्रन्थेषु अपि
ईदृशवाक्यप्रयोगे सति भवद्भिराक्षेपः न कर्तव्यः। एवं रोड मध्ये गर्तः भवति, पैच वर्क क्रियते, तर्हि अस्माकं शास्त्रे अपि पैच वर्क सहन्तां तत् न कृतं भवद्भिः। तस्मात् वयमपि अक्षरमक्षरम् अन्विष्य खण्डयामः। शठं प्रति शाठ्यम् इति वृद्धा उक्तवन्तः। शठं प्रति शाठ्यम्, शठं प्रति न मार्दवम्। बहु स्पष्टं खलु। तत्र वह्निमत्वम् इत्यत्र तत्र मत्वं त्यज्यते इत्येतत् किमर्थं वह्निमान् इत्युक्तं वृथा वह्निः इत्युच्यतां, किमर्थं तत् त्यागार्थम् उच्यते वा तत् इति वयमपि प्रहारं कुर्मः। एतत् किम् अस्ति, फैटिङ्ग् कर्तारः प्रहरामि एवं करोमि इति पुरस्तात् आगच्छन्ति, वयं हे मास्तु मास्तु भो मास्तु भो एवं गच्छामः चेत् तस्य धैर्यं वर्धते। किं करोति इति किञ्चित् एवं खडा करके तिष्ठन्तु, तस्या अरे स्ट्राङ्ग् अस्ति खलु, किञ्चित् सोपि किञ्चित् भीतो भवति। खण्डनकर्तॄणां दौर्बल्यं किं, तेषां क्षेत्रे रन्ध्रान्वेषणं कर्तव्यं, तदा खण्डनकर्तारः पलायन्ते।